श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ सप्तषष्टितमं दशकम्। स्फुरत्परानन्दरसात्मकेन त्वया समासादिगभोगलीलाः असीममानन्दभरं प्रपन्ना महान्तमापुर्मदमम्बुजाक्ष्यः निलीयते सौमयिमय्यमारं रमापतेर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोदितो भोः राधाभितान्तावदजातगर्वापपिप्रियाङ्गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह त्वयिरविहारकारी तिरोहिते तत्त्वयि जाततापाः समं समेता कमलायताक्षः वने त्वां परिमार्गयन्त्यो विषादमापोर्भगवन्नपारम् आचूतः चम्पककर्णिकाराः मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्त्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ती त्वां भावना चक्षुषी वीक्ष्य काचित्तापं सखीनां त्रिपुनीचकारा वदात्मिकास्ता यमुना तटान्ते तवानुचक्रः किल चेष्टितानि विचिन्त्य भूयोऽपि तथैव मातां तया विमुक्तां ददुषुश्च राधा ततः समन्ता विपिने समन्तात् तमोऽवतारावधिमार्गयन्त्यः पुनः विमिश्रा यमुना तटान्ते दृशं विलेपुश्च जगोर्गुणांस्ते तथा व्यथा सङ्कुलमानसाना व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा प्रादुरासीरविमन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्द्यः सहसा तदानीं किं न चक्षुः प्रमदातिभाराः सत्वं गदां पालय मारुतेश इति श्रीमन्नारायणीये भगवतस्थिरोधारादिवर्णनं नाम सप्तषष्टितमं दशकं समाप्तं। नारायणखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।